शतशो निपेतुर्नभसोचला स्वाहा ॐ इति क्रोधसमात्मातमापदन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वथा यददाकरोत् स्वाहा ॐ साक्षिप्त्वा तस्य वैपाशन्तम् बबन्ध महासुरम् तत्याजमाहिषम् रूपम् सोऽपि बद्धो महामृधे स्वाहा ॐ ततः सिंहो भवत्सद्यो यावत्तस्याम्बिकाशिरः छिनत्वितावत्पुरुषः खड्गपाणिरदृश्यत स्वाहा ॐ तत एवाश पुरुषम् देवी चिच्छेदसायकैः तम् खड्गचर्मणा सार्धम् ततः सोऽभून्महागज स्वाहा ॐ करेण च महासिंहम् तम् च कर्ष च कर्ज च कर्षतस्तु करम् देवी खड्गेण नरकृन्तत स्वाहा ॐ ततो महासुरो भोजो माहिषम् वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यम् सचराचरम् स्वाहा ॐ ततः क्रुद्धा जगन्माता चण्डिका पानवोत्तमम् पपो पुनः पुनश्चेव जहासारुणलोचना स्वाहा ॐ नर्दचासुरस्वोऽपि बलवीर्यमदोद्धतः विषाणाभ्याम् च जिक्षेप चण्डिकाम् प्रतिभूधरान् स्वाहा ॐ सा च तान् प्रहिताम् स्तेन चूर्णयन्ती शरोत्करैः वाददम् मदोद्भूतमुखरागाकुलाक्षरम् स्वाहा ॐ देव्युवाच स्वाहा ॐ गर्ज गर्ज क्षणम् मूढमधुजावत् पिबाम्यहम् मया त्वयः तेऽत्रैव गर्जिष्यन्त्याशु देवता स्वाहा ॐ ऋषिरुवाच स्वाहा ॐ एवमुक्त्वा समुत्पत्य सारूढा तम् महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् स्वाहा ॐ ततः सोऽपि पदाक्रान्तस्तजा निजमुखात्पतः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः स्वाहा ॐ अर्धनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः स्वाहा ॐ ततो हाहाकृतम् सर्वम् दैत्यसैन्यन्ननाशदत् प्रहर्षम् च परम् जग्मुः सकला देवतागणा स्वाहा ॐ तुष्टुपुस्ताम् सुरा देवीम् सह दिव्यैर्महर्षिभिः जगर्गन्धर्वपतयो नृदश्चाप्सरो गणाः ॐ स्वाहा नमो देव्ये महादेव्ये शिवाजे सततं नमः नमः प्रकृत्ये भद्राजे निजताः प्रणतास्मताम् साङ्गाजे सपरिवाराजे सवाहनाजे सायुधाजे सशक्तिकाये सर्वमङ्गलविग्रहाजे अष्टाविंशतिवर्णात्मिकाये श्रीमहालक्ष्मी देव्ये नागवल्ली दलद्वयजुताम् कुङ्कुमाक्षतपुष्पैरभ्यर्चिताम् सघृताम् मधुपुष्पसहिताम् इमाम् महाहुतिम् समर्पयामि नमः स्वाहा ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती चतुश्चत्वारिंशन्मन्त्रात्मिका तृतीयाध्याय देवता सर्वजनवशङ्करी भक्तबाबक्षयकरी अरातिकुलभयङ्करी सकलभुवनशिवङ्करी सदाशिवप्रियङ्करी नारायणमनोहरी श्री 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 महालक्ष्मी देवी श्री सप्तशती चण्डिका प्रीयताम् जय दुर्गे शिवदुर्गे हरदुर्गे ध्यानम् कालाभ्राभाङ्कटाक्षैरविकुलभजताम् मौलिपद्मेन्दुरेखाम् शङ्खम् चक्रम् कृपाणम् त्रिशिखमपि करेरुद्वहन्तीम् त्रिनेत्राम् सिंहस्कन्धाधिरूढाम् त्रिभुवनमखिलम् तेजसा पूरयन्तीम् ध्यायेद्दुर्गाम् जयाख्याम् त्रिदश परिवृताम् सेविताम् सिद्धिकामैः ॐ नमश्चण्डिकायै ॐ ऋषरुवाच स्वाहा ॐ शक्रादयः सुरगणानि हतेति वीर्ये तस्मिन् दुरात्मनि सुरारि परे च देव्या तान् तुष्टुवः प्रणतिरम्रशिरोधराम् सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहा स्वाहा ॐ देव्या जजातदमिदम् जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेव महर्षिपूज्याम् भक्त्यान्नतास्मपि ददातु शुभानि सा न स्वाहा
ॐ यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय च शुभभजस्य मतिं करोतु स्वाहा ॐ या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतभिलां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जातान् त्वान्नता स्म परिपालयते विश्वं स्वाहा ॐ किं वर्णजानरूपमचिन्त्य मे तत्किञ्चातिवीर्यमसुरक्षदकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु स्वाहा ॐ हेतुः समस्तजगतान् त्रिगुणापि दोषैर्नज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या स्वाहा ॐ यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य न तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च स्वाहा ॐ या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमाहिते विस्वाहा ॐ शब्दात्मिकासु विमलर्यदिशां निधानमुद्गीतरम्यपदपाठवतां च साम्नाम् देवी त्वयि भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री स्वाहा ॐ वेदासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरणौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा स्वाहा ॐ ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण स्वाहा ॐ दृष्ट्वा तु देवि कुपितं भृकुटीकराळमुद्यच्छशाङ्कसदृशच्छलिजन्न सद्यः प्राणान्ममोच महिषस्तदतीव चित्रं कैर्जीव्यते कुपितान्तकदर्शनेन स्वाहा देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि गोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य स्वाहा ॐ ते सम्मता जनपदेषु धनानि तेषां यशांसि रजसीदति बन्धुवर्गः धन्यास्त एव निभृतात्मजभृत्यजारा येषां सदा भुजयदा भवती प्रसन्ना स्वाहा ॐ धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृतीकरोति स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदाननु देवि तेन स्वाहा ॐ दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थैः स्मृतामतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणि कात्मदन्या सर्वोपकारकरणाय सदार्द्रजत्ता स्वाहा ॐ एभिर्हतैर्जगदुपैति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिकं यदिवं प्रयान्तु मत्वेदनो न महितान् विनिहंसि देवि स्वाहा ॐ दृष्ट्वैव किन्न भवती प्रकरोति भस्म सर्वासुरान् रसुजत्प्रहिनोषि शस्त्रम् लोकान् प्रजान्तिरपपोऽपि हि शस्त्रपूता इत्थं वदर्भवति तेष्वभितेषु साध्वी स्वाहा ॐ खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागतावलयमं सुमदिन्दुखण्डयो ज्ञाननन्तमविलोकजतां तदेतत्स्वाहा ॐ दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्य मतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वीरिष्मविप्रगणिदेव दयात्मजयत्वं स्वाहा ॐ केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिकुत्र चित्ते कृपा समरणिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि स्वाहा ॐ त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातन्त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तमस्माकमुन्मदसुरारि भवन्नमस्ते स्वाहा ॐ शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्मरेण नः पाहि चापज्यानुस्मरेण च ह्रीं महालक्ष्मी स्वाहा ॐ राज्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे
ब्राह्मणेनात्मशोलस्य उत्तरस्यान्तथेश्वरी ह्रीं महालक्ष्म्यै स्वाहा ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि ते रक्षास्मांस्तथा भुवन् ह्रीं महालक्ष्म्यै स्वाहा ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके सङ्गीनतैरस्मान् रक्ष सर्वतः ह्रीं महालक्ष्म्यै स्वाहा ॐ वृषर्वाच स्वाहा ॐ एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः स्वाहा ॐ भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् स्वाहा ॐ देव्युवाच स्वाहा ॐ विगतान् त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं स्वाहा ॐ देवावूचु स्वाहा ॐ भगवत्याकृतं सर्वं न किञ्चिदवशिष्यते स्वाहा ॐ यदजन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदेघस्त्वजास्माकं महेश्वरि स्वाहा ॐ संस्मृता संस्मृतात्मन्नो हिंसेथाः परमापदः यस्य मर्त्यस्य वेरेभिस्त्वां स्तोष्यत्यमलानने स्वाहा ॐ तस्य वित्तर्थिविभवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्नात्वं भवेथा सर्वदाम्बिके स्वाहा ॐ ऋषर्वाच स्वाहा ॐ यदि प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप स्वाहा ॐ इत्येतत् कथितं भोपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी स्वाहा ॐ पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो स्वाहा ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते ह्रीं ॐ स्वाहा ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै निजताः प्रणतास्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सर्वमङ्गलविग्रहायै त्रिवर्णात्मिकायै श्रीशक्तिलक्ष्मीदेव्यै नागवल्लीदलध्वजयुतां कुङ्कुमाक्षतपुष्पैरभ्यर्चितां सघृतां भूगीफलसहिताम् इमां महाहुतिं समर्पयामि नमः स्वाहा ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती द्विचत्वारिंशन्मन्त्रात्मिका चतुर्थाध्याय देवता सकलभुवनपरिपालना रोगशोकार्णवतरणी भक्तजनपुण्यभाग्यपरिपाका दीनार्तत्राणदक्षावरा भीतिशूलखड्गकरा आदिव्याधिसमस्तरोगहरणा श्री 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 जयदुर्गादेवी श्री सप्तशती चण्डिका प्रीयताम् जयदुर्गे शिवदुर्गे हर दुर्गे महालक्ष्म्या इमानि नमः अस्य श्री महासरस्वती स्वरूपचण्डी उत्तरचरित्रस्य रुद्र ऋषिः अनुष्टुप्छन्दः श्री महासरस्वती देवता भ्रामरी बीजं भीमा शक्तिः सूर्यस्तत्त्वं सामवेदस्वरूपं श्री महासरस्वती प्रीत्यर्थे काम्यार्थे उत्तरचरित्रहवने विनियोगः ध्यानं घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्ददतीं घनान्दबलशच्छीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भाधिने ॐ नमश्चण्डिकायै ॐ क्लीं ऋषर्वाच स्वाहा ॐ पुराशुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यज्ञभागाश्च हृदामदबलाश्रयात् स्वाहा ॐ तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कूपेन मथजाम्यं च चक्राते वरुणस्य च स्वाहा ॐ तावेव पवनर्थिं च चक्रधर्मह्निकर्म च ततो देवावनिर्भूता भ्रष्टराज्याः पराजिताः स्वाहा ॐ हृदाधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः
महासुराभ्याम् ताम् देवीम् संस्मरम् च पराजिताम् स्वाहा ॐ तयास्माकम् वदो दत्तो यथा वत्सु स्मृताखिलाः भवताम् नाशयिष्यामि तत्क्षणात् परमापद स्वाहा इति कृत्वा देवाहि भवन्तन्नगेश्वरम् जग्मस्तत्र ततो देवीम् विष्णुमायाम् प्रदुष्टुव स्वाहा ॐ देवा ओजु स्वाहा ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै निरताः प्रणताः स्मराम् स्वाहा ॐ रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः न्योत्सनायै चेन्द्रोपिण्यै सुखायै सततं नमः स्वाहा ॐ कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैरृत्यै भूभृताम् लक्ष्मी सर्वाण्यै ते नमो नमः स्वाहा ॐ दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः स्वाहा ॐ अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु विष्णुमादेवी शब्दिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु विष्णुमादेति शब्दिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु विष्णुमादेति शब्दिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा
ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ इन्द्रिया सर्वभूतेषु भ्रान्तिरूपेण रूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा ॐ या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवानामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्यै देव्यै नमो नमः स्वाहा ॐ चितिरूपेण जागृत्स्रवे तद्व्याप्य स्थिता जगत् नमस्तस्यै स्वाहा ॐ चितिरूपेण जागृत्स्रवे तद्व्याप्य स्थिता जगत् नमस्तस्यै स्वाहा ॐ चितिरूपेण जागृत्स्रवे तद्व्याप्य स्थिता जगत् नमस्तस्यै नमो नमः स्वाहा ॐ स्तुतासुरैः पूर्वमभीष्टसंश्रजा तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्वाहा ॐ या साम्प्रतं चोद्धतैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या जत्स्मृता तत्क्षणमेव हन्ति नः सर्वापतो भक्तिविनम्रमूर्तिभिः स्वाहा ॐ ऋषिरुवाच स्वाहा ॐ एवं स्तवादयुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्यान् नृपनन्दन स्वाहा ॐ साब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिस्तूयते त्रका शरीरकोशतस्यास्याः समुद्भूता ब्रवीच्छिवा स्वाहा ॐ स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः स्वाहा ॐ शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते स्वाहा ॐ तस्यां विनिर्गतायान्तकृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रजा स्वाहा
ॐ ततोऽम्बिकाम् परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्शचण्डो मुण्डस्य प्रत्योषम् हरिशुम्भयो स्वाहा ॐ ताभ्याम् शुम्भाय चाख्याता सातीव समनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् स्वाहा ॐ नैव तादृक्मचिद्रूपम् दृष्टम् केन चिदुत्तमम् ज्ञायताम् काप्यसो देवी गृह्यताम् च सुरेश्वर स्वाहा ॐ स्त्रीरत्नमतिचार्वङ्गीर्तियोतयन्ती द्विषस्त्विषा सा तु तिष्ठति दैत्येन्द्रताम् भवान् द्रष्टुमर्हति स्वाहा ॐ यानि रत्राणि मनजोगजाश्वादीनि वै प्रभो त्रैलोक्येतु समस्तानि साम्प्रतम् भान्ति ते गृहे स्वाहा ॐ ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिताततविश्चायम् तथैवोच्चैश्रवाहज स्वाहा ॐ विमानम् हंस संयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमहानीतम् यदासीत् वेदसोद्भुतम् स्वाहा ॐ निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्कनीम् ततोताभिर्मालामम्लानपङ्कजाम् स्वाहा ॐ छत्रन्ते वारुणङ्गेः काञ्चनस्राभितिष्ठति तथायम् स्यन्दरवरोजः पुरासीत् प्रजापते स्वाहा ॐ मृत्योरुत्क्रान्तिदान नाम शक्तिरेषत्वजा हृदा पादशरीरराजस्य प्रातस्तव परिग्रहे स्वाहा ॐ निशुम्भस्याभ्युदाताश्च समस्ता रत्नजातयः मन्भिश्चापि ततो तुभ्यमग्निशौचे च वाससी स्वाहा ॐ एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते स्वाहा ॐ ऋषिरुवाच स्वाहा ॐ निशम्येतिपदः शुम्भस्य तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्यापहासुराम् स्वाहा ॐ इति चेतिजभक्तम् यासा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स्वाहा ॐ स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा ते गीताम् ततः प्राहस्रक्ष्णम् मधुरया गिरा स्वाहा ॐ दूत वाच स्वाहा ॐ दूत उवाच सरस्वत्यै स्वाहा ॐ देवेत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः स्वाहा ॐ अव्याहताख्यः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यानिः सजदाः शृणस्व तत्स्वाहा ॐ मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वानुपाश्रामि पृथक् पृथक् स्वाहा ॐ त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नम् च हृत्मा देवेन्द्रवाहनम् स्वाहा ॐ क्षीरोदमथनोद्भूतमश्वरत्नम् ममामरैः उच्चैः श्रवससाङ्ग्यम् तत्प्रणिपत्य समर्पितम् स्वाहा ॐ यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्वाहा ॐ स्त्रीरत्नभूतान् त्वाम् देवि लोके मन्यामहे वयम् सात्ममस्मानुपागच्छतो रत्नभुजो वयम् स्वाहा ॐ वाम् वाममानुजम् वापि निशुम्भमुरुविक्रमम् भजत्पञ्चन्तलापाङ्गिरत्नभूतासि मय्यतः स्वाहा ॐ परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् प्रदस्वाहा ॐ ऋषिरुवाच स्वाहा ॐ इत्युक्त्वा सा तदा देवी गम्भीरान् तस्मिदा जगौ दुर्गा भगवती भद्राजे गन्धार्यते जगत्स्वाहा ॐ देव्युवाच स्वाहा ॐ सत्यमुक्तम् त्वजानात्र मिथ्या किञ्चित् त्वजाजितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः स्वाहा ॐ किन्त्वत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञा जागृता पुरा स्वाहा ॐ यो माञ्जेत सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भक्ता भविष्यति स्वाहा ॐ तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः माम् जित्वा किञ्चिरेणात्र पाणिम् गृह्णातु मे लघु स्वाहा ॐ दूत उवाच महासरस्वत्यै स्वाहा ॐ अवलिप्ता स देवन्तम् देवि ब्रूहि ममाग्रतः
त्रैलोक्येकः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयो स्वाहा ॐ अन्येषामपि दैत्यानां सर्वे देवानवैयुधे तिष्ठन्ति सम्मुखे देवि किं पुनस्त्रे त्वमेकिका स्वाहा ॐ इन्द्राद्याः सकला देवास्तस्थर्येषान्न संयुगे शुम्भादीनां कथन्तेषां स्त्रीप्रजास्य सम्मुखं स्वाहा ॐ सात्वं गच्छमये वोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धोतगौरवागमिष्यसि स्वाहा ॐ देव्यवाच स्वाहा ॐ एवमेतद्बले शम्भो निशुम्भश्चातिवीर्यमान् किं करोमि प्रतिज्ञा भेदतनालोचिता पुरा स्वाहा ॐ सत्त्वं गच्छमयोक्तन्ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् ॐ स्वाहा ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै निजताः प्रणतास्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सर्वमङ्गलविग्रहायै विष्णुमादाय त्रयोविंशतिदेवता शक्तिसमूहसहितायै कामराजबीजाधिष्ठात्रिये श्रीमहासरस्वती देव्यै नागवल्ले दलध्वजयुतां कुङ्कुमाक्षतपुष्पैरभ्यर्चितां सभृतां बीजापूरफलसहितां इमां महाहुतिं समर्पयामि नमः स्वाहा मंगलकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती 39शताधिकशतमन्त्रात्मिका पञ्चमाध्याय देवता विचित्रवाग्विभूतिविलासकरी सर्वामराजितनुराज सन्तोषकरी प्रपञ्च सृष्टिपारीण विधिपुरुष मनोहरी सकल वेदागमनकरी स्फटिकमालाकरी वीणा पुस्तकाभयवरकरी श्री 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 महासरस्वती देवी श्री सप्तशती चण्डिका प्रीजतां जय दुर्गे शिवदुर्गे हरदुर्गे ध्वजानं नागाधीश्वरविष्टरां फणिफणोत्तं सोरुरत्नावलीभास्वद्देहलतां दिवाकर्णिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धदूरां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच स्वाहा ॐ इत्याकर्ण्यपदो देव्यास्तदूतो वर्षपूरितः समाजश्च समागम्य दैत्यराजाय विस्तरात् स्वाहा ॐ तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरणात् ततः सक्रोधप्राहदैत्यानामतिबन्धूं मृलोचनं स्वाहा ॐ हे धूम्रलोचनाशत्वं सुसैन्यपरिवारितः तामाजनबलाद्दुष्टां केशाकर्षणविह्वलां स्वाहा ॐ तत्परदिक्रणदः कश्चिद्यदिवोत्तिष्ठते परः सहन्तव्योमरोपापि यक्षो गन्धर्व एव वा स्वाहा ॐ ऋषर्वाच स्वाहा ॐ तेनाज्ञप्रस्ततः शीघ्रं सदैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणामसुराणां धृतञ्जयो स्वाहा ॐ सदृष्ट्वा तां ततो देवीं तुहिना जलसंस्थितां जगादोच्चैः प्रदाहीतमूलं शम्भनिशम्भयो स्वाहा ॐ नचयत्प्रीत्याद्य भवति मद्भर्तारमुपयिष्यति तदोबलान्नजां येषकेशाकर्षणविह्वलां स्वाहा ॐ देव्यवाच स्वाहा ॐ दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नजसमामे वन्दतः किं ते करोम्यहं स्वाहा ॐ ऋषर्वाच स्वाहा ॐ इत्युक्तः सोऽभ्यतावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसाचकाराम्बिका ततः स्वाहा ॐ अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका यथैस्तीक्ष्णैस्तथा शक्तिपरस्वती स्वाहा ॐ ततोऽथुतसलकोपात् कृत्वा नादं सुभैरवम् पवातासुरसेनायां सिंहो देव्यास्मवाहन स्वाहा ॐ कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य जाधरेणान्यान् सदगानमहासुरान् स्वाहा
ॐ केषाञ्चित् पाठयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् स्वाहा ॐ विच्छिन्नवाह शिरसः कृतास्तेन तथा परे पपोजरुधिरम् कोष्ठादन्येषान् धृतकेसरः स्वाहा ॐ क्षणेन तत्बलं सर्वं क्षयन्नीतं महात्मना देव्यावाहनेनातिकोपिना स्वाहा ॐ श्रुत्वा तमसरं देव्या निहतं धूम्रलोचनं बलं चक्षुरितं कृत्स्नं देवी केसरिणा ततः स्वाहा ॐ चकोपदेत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास ततो चण्डमुण्डो महासुरो स्वाहा ॐ हे चण्ड हे मुण्डबलेर्बहुभिः परिवारितो तत्र गच्छत गत्वा ससासवानीयताल्लघ स्वाहा ॐ केशेष्वाकृष्य पद्मा वाजिदिवः संशयोनिधि तदा शेषायुधेः सर्वे रसुरैर्विजहन्यतां स्वाहा ॐ तस्यां हतायां दुष्टायां सिंहे च विनिपातुते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ स्वाहा ॐ नमो देव्ये महादेव्ये शिवाजे सततं नमः नमः प्रकृत्ये भद्राजे निजताः प्रणताः स्मतां साङ्गाजे सपरिवाराजे सवाहनाजे सायुधाजे सशक्तिकाजे सर्वमङ्गलविग्रहाजे विष्णुमादाय त्रयोविंशतिदेवता शक्तिसमूहसहिताये भगवत्यै शताक्षी धूम्राक्षी देव्ये नागवल्ली दलध्वजयुतां कुङ्कुमाक्षतपुष्पैरभ्यर्चितां सघृतां खण्डसहिताम् इमां महाहुतिं समर्पयामि नमः स्वाहा जयन्ते मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवते चतुर्विंशति मन्त्रात्मिका षष्ठाध्याय देवता कलिकल्मषनिखिलतोषनिशोधिनी सकल भुवन मण्डल निकल विनाशिनी सर्वदेवसुतमङ्गल गुणविलासिनी सकल भुवन मण्डल सृष्टिपालना विनोदिनी देदीप्यवानमन्हि सोमार्कनेत्र रश्मिमालिनी कटाक्षधृत कल्याण दयाशालिनी श्री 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 पद्मावती देवी श्री सप्तशती चण्डिका प्रीयताम् जय दुर्गे शिव दुर्गे हर दुर्गे ध्यानं ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं यस्तेकाङ्घ्रिं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां निजर्जनिलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिबालाम् ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच स्वाहा ॐ आज्ञप्तास्ते ददोतेत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गपरोपेतायैरभ्युद्यता यथा स्वाहा ॐ ददृशस्ते ततो देवीमी श्रद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे वहति काञ्चने स्वाहा ॐ ते दृष्ट्वा तां समातातपुद्यमं चक्ररुद्यताः आकृष्टजापासिधरास्तथान्ये तत्समीपगाः स्वाहा ॐ तदन्तो पञ्चकारोच्छेदम्बिका तानरीन् प्रति कोपेन दास्यामदनं वशीवर्णमभूत्तदा स्वाहा ॐ भृकुडीकुटिलात्तस्याललाटफलकाद्रुतं कालीकराळमदनामिनिष्क्रान्तासिपाशिनी स्वाहा ॐ विचित्रखट्वाङ्गधरा नरमाला विभूषणा दीपिदर्भपरिधाना शुष्कवां सातिभैरवा स्वाहा ॐ अतिविस्तारमदनादिपालनभीषणा निमग्ना रक्तनयनादा पूर्तिर्मुखा स्वाहा ॐ सा वेगेन प्रतिजाघादयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षणतद्बलं स्वाहा ॐ पार्श्वनिग्राहाङ्कुशग्राहयोधघण्टा समन्वितान् समादायैकहस्तेन तेन मुखे जिक्षेपवारणान् स्वाहा ॐ तथैव योधं तुरगे रथं सारथिना सह निक्षिप्य वक्त्रे दशने सर्वयन्तगभीरवं स्वाहा ॐ एकं जग्राह केशे सुग्रीवायामथता परं पादेनाक्रम्य चैवान्यमवसान्यमुपोथयत् स्वाहा ॐ तैर्मुक्तानि सहस्राणि महास्त्राणि तथा सुरैः मुखेन जग्ना हर्षादशनैर्मथितान्यपि स्वाहा ॐ तद्बलं सर्ववसुराणां दुरात्मनां ममृता भक्षयच्चान्यानन्यांश्चाताडयत् तथा स्वाहा
ॐ असिनानि हताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरादन्ताग्राभिहतास्तथा स्वाहा ॐ क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिरुद्रावतां कालीमतिभीषणां स्वाहा ॐ शरवर्षैर्महाभीमेर्भीमाक्षीं महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रश स्वाहा ॐ तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबहो निघनोदरं स्वाहा ॐ ततो जहासा दृशा भीमं भैरवनादिनी काळीकराळवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला स्वाहा ॐ उत्थाय च महासिंहं देवी चण्डपथावता गृहीत्वा चास्य केशे गुरुस्तेनासिनाच्छिनत् स्वाहा ॐ अथ मण्डोऽभ्युतावत्तान् दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भोमो सा खड्गाभ्यहतं वृषा स्वाहा ॐ हरदेशं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशोभेजे भयातुरं स्वाहा ॐ शरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डात्मः समिश्रवभ्येत्यदण्डिकां स्वाहा ॐ मजातवात्रोपहृतो चण्डमुण्डो महापशु युद्धयज्ञेष्पजं शुम्भं निशुम्भं च हनिष्यसि स्वाहा ॐ ऋषरवाच स्वाहा ॐ तावानीतो ततो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावच स्वाहा ॐ यस्माच्चण्डं च मुण्डं च गृहीत्वात्ममुपागता चामुण्डेति ततो लोके ख्याता देव भविष्यसि ॐ स्वाहा ॐ नमो देव्ये महादेव्ये शिखायै सततं नमः नमः प्रकृत्यै भद्रायै निजताः प्रणतास्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सर्वमङ्गलविग्रहायै भगवत्यै कर्पूरबीजाधिष्ठात्रिये श्रीकाली चामुण्डादेव्यै नागवल्ली दलद्वजयुतां कुङ्कुमाक्षतपुष्पैर्भर्जितां सधृताम् उष्माण्डखण्डसहितां इमां महाहुतिं समर्पयामि नमः स्वाहा जयन्ती मङ्गलकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती सप्तविंशति मन्त्रात्मिका सप्तमाध्याय देवता मत्तमातङ्गकलहं समन्दरदना मन्दगमना मध्यामोदभरितकुन्दरदना अलिपूर्णेन्दुबिम्बवदना चञ्चत्सौन्दर्यसन्दोहबन्धीकृतरतिवदना उत्पलनीकाशानीलसौन्दर्यस्यामीकृतसकलभुवनप्रेमनिष्यन्दिनी करुणाकटाक्षविमलकटिबद्धा रत्नकिङ्किणी जालमञ्जुरदना श्री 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 मातङ्गी देवी श्री सप्तशती चण्डिका प्रीयताम् जय दुर्गे शिवदुर्गे हरदुर्गे ध्यानम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणजापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावजे भवानीम् ॐ नमश्चण्डिकायै ॐ ऋषर्वाच स्वाहा ॐ चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयिते श्मशुरेश्वर स्वाहा ॐ ततः कोपपराधेन देता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः स्वाहा ॐ अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बोनां चतुरशेधर्निर्यान्तुत्वबलैर्वृता स्वाहा ॐ कोटिवीर्याणि पञ्चादशशुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया स्वाहा ॐ कालकादोर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम स्वाहा ॐ इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृतः स्वाहा ॐ आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरं स्वाहा ॐ ततः सिंहो महानाथमतीव कृतवान् नृप घण्टास्वनेन दन्नाथमम्बिका चोपबृंहयत् स्वाहा
ॐ धनर्ज्या सिंहघण्टानान्नादापूरितिन्मुखा निनादैर्भीषणैका काली जिज्ञे विस्तारितानघा स्वाहा ॐ तन्निनादमपश्यत्यदैत्यसैन्यैस्तदर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिता स्वाहा ॐ एतस्मिन्नन्तरे भूपविनाशाय शरद्दिशाम् भवायामरसिंहानामतिवीर्यबलान्विता स्वाहा ॐ ब्रह्मेशवः विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्करं जगद्रूपैः चण्डिकायै स्वाहा ॐ यस्य देवस्य जद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुराण्योद्धमादलौ स्वाहा ॐ हंसयुक्तविमानाग्रे राक्षसोत्लकमण्डलः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते स्वाहा ॐ माहेश्वरी वृषारूढा त्रिशूलभरधारिणी महाहिमरदा प्राप्ता चन्द्ररेखा विभूषणा स्वाहा ॐ कौमारी शक्तिहस्ता च मयूरभरवाहना योद्धमभ्याजयोदीत्यानम्बिका गुहरूपिणी स्वाहा ॐ तथैव वैष्णवी शक्तिर्गरुडो परिसंस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाजयो स्वाहा ॐ यज्ञवाराहमतरं रूपय्या बिभ्रतो हरेः शक्तिः साप्याजयो तत्र वाराहीं बिभ्रति तनुं स्वाहा ॐ नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्प्रहराक्षयपक्षिप्तनक्षत्रसंहृति स्वाहा ॐ वज्रहस्ता तथैवेन्द्रियगजराजो परिस्थिता प्राप्ता सहस्रणजना यथा चक्रस्तथैव सा स्वाहा ॐ ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकां स्वाहा ॐ ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतिर्ण्यादिनी स्वाहा ॐ हरिन्द्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो स्वाहा ॐ ब्रूहि शुम्भन्निशुम्भन् च दानवापतिगर्भितौ ये चान्ये दानवास्तत्र युक्ता च समुपस्थिता स्वाहा ॐ त्रैलोक्यमिन्द्रोलभतान् देवाः सन्तु हविर्भुजः यूयं प्रजातपातालं जगजीवितुमिच्छतः स्वाहा ॐ बलाबले पातथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छतु धृप्यन्तु मत्शिवाः पिशिते नमः स्वाहा ॐ यतो नियुक्तो दौत्येन तदा देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिन् स्तवः साख्यातिमागता स्वाहा ॐ ते पश्यत्तावचो देव्याः शर्माख्यातं महासुराः अमरशापूरिता जग्मुर्यत्र गात्याजनी स्थिता स्वाहा ॐ ततः प्रथममेवाग्रे सरशक्तिवृष्टिभिः वर्षरुद्धतामर्षास्तान् देवीमवराणि स्वाहा ॐ साजतान् बृहदान् बाणान् शूलशक्तिपरस्वधान् चिच्छेदलीलयात्मादधनुर्भक्तेर्महेशभिः स्वाहा ॐ तस्याग्रतस्तथा काले शूलपादविदारितान् खड्वाङ्गपोथितांश्चारीन् कुर्वते व्यतरत्तदा स्वाहा ॐ कमण्डलजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रोऽन्येन येन स्मधापति स्वाहा ॐ माहेश्वरीत्रसोनेन तथा चक्रेण वैष्णवे नीत्याङ्गघान कौमारी तथा शक्यातिकोपना स्वाहा ॐ ऐन्द्रीपुरुषपातेन सदो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रथिरौघप्रवर्षिण स्वाहा ॐ तुण्डप्रहारविध्वस्तातं श्राग्रक्षतवक्षसः वाराहमूर्त्याञ्जमतंश्चक्रेण तविदारिताः स्वाहा ॐ दखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च दादाजो नादापूर्णदिगम्बरा स्वाहा ॐ चण्डाट्टहासे रसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चखातार्थसा तथा स्वाहा ॐ इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विबुधैर्नेशर्देवारिसैनिका स्वाहा ॐ पलाजनवरान् दृष्ट्वा दैत्यान् मातृगुणार्पितान् योद्धुमभ्याजयो क्रुद्धो रक्तबीजो महासुर स्वाहा ॐ तस्यादर्यदा भूमौ पदात्यस्य शरीरतः समत्पतिमेदिन्ध्यान् तत्प्रमाणो महासुर स्वाहा ॐ यूथे सकदा पारेन्द्रशक्त्या महासुरः ततश्चेन्द्रे स्ववज्रेण रक्तबीजमताडयत् स्वाहा ॐ कुलितेनाह तस्या सपुहसुस्रावशोणितम् समर्थस्थस्तदा योद्धास्तद्रूरास्तत्पराक्रमा स्वाहा ॐ यावन्तः पतितास्तस्य तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमा स्वाहा
ॐ ते चापीषुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं स्वाहा ॐ वज्रपातेन क्षतमस्य शिरोजदा वाहरक्तं पुरुषास्ततो जाताः सहस्रशः स्वाहा ॐ वैष्णवे समरे चेनञ्चक्रेणाभिदधानः गजजाताणनामास ऐन्द्रियतमसुरेश्वरं स्वाहा ॐ वैष्णवे चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशा जगद्व्याप्तं तत्प्रमाणैर्महासुरे स्वाहा ॐ शक्त्या जघानकौमारी वाराही चतुर्भासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स्वाहा ॐ सजापि विगतया देत्यः सर्वा एवाहनपृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः स्वाहा ॐ तस्याः तस्य बहुधा शक्तिशूलातिभिर्भ्रुवि पपातजो वै रक्तो हस्तेनाशंसदशोऽसुरा स्वाहा ॐ तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तनासीत्तदो देवा भजमाजग्मुरुत्तमम् स्वाहा ॐ तान् विषण्णान् सुरान् दृष्ट्वा मृडिला प्राहसत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु स्वाहा ॐ मत्स्यस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीक्षत्वं वक्त्रेणानेन वेगिना स्वाहा ॐ भक्षयन्ते च रणे तदुत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षीण रक्तो गमिष्यति स्वाहा ॐ भक्ष्यमाणास्त्वजा चोग्रणितोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिदगानतं स्वाहा ॐ मुखेण काली जगृहे रक्तबीजस्य शोणितं ततो सा वाचखानागृहृतया तत्र दण्डिकां स्वाहा ॐ न चास्या वेदनां चक्रे कदापातोऽल्पिकामपि तस्याः तस्य देहात्मबहुसहस्रावशोणितं स्वाहा ॐ यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रदेच्छति मुखे समुद्गतायेस्या रक्तपातान् महासुरा स्वाहा ॐ तांश्चखादाथ चामुण्डा पपूतस्य दशोणितं देवी शूलेन वज्रेण बाणेन सभिररष्टिभिः स्वाहा ॐ जघानरक्तबीजं तञ्चामुण्डा पीतशोणितं सपपातमहे पृष्ठे शस्त्रसङ्घसमाहत स्वाहा ॐ नेरक्तश्च महीपालरक्तबीजो महासुरः तदस्ते हर्षमतुलमपापस्त्रदशानृप स्वाहा ॐ तेषां मातृगणो जातो ननर्तासृङ्मदोत्थतत्वाहा ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सर्वमङ्गलविग्रहायै भगवत्यै ब्राह्म्यादि अष्टमातृका सहितायै श्रीरक्ताक्षी देव्यै नागवल्लीदत्तजलतां कुङ्कुमाक्षतपुष्पैरभ्यर्चितां सभृताम् इक्षुखण्डसहिताम् इमां महाहुतिं समर्पयामि नमः स्वाहा ॐ जगन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती त्रिषष्टिमन्त्रात्मिका अष्टमाध्याय देवता तरुणारुणसमान शुभशोभा गुणनजन प्रेमार्द्रे सकलभुवनमात्रे अणिमाधिभिरर्चितदयार्दे मन्दस्मितवदने पादावनदनशोकहरण निपुणे श्री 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 ललिता भवानी देवी श्री सप्तशती चण्डिका प्रीयताम् हर दुर्गे ध्वजानम् ॐ बन्धुसुताङ्गनिभं ऋजुराक्षमालां पाशाङ्कुशौजवरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलाफलनं त्रिनेत्रमर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ नमः चण्डिकायै ॐ राजोवाच स्वाहा ॐ विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजपथाश्रितं स्वाहा ॐ भोजश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपात्यते चकारशम्भो यत्कर्मणि शुम्भश्चातिकोपनः स्वाहा ॐ ऋषिर्वाच स्वाहा
ॐ चकारगोपमुदलं रक्तबीजे निपात्यते शुम्भासनानि शुम्भश्च तेष्मन्येषु दाहवे स्वाहा ॐ हन्यमानं महासैन्यं विलोक्ष्यामर्षमुद्वहन् अभ्यधावन् शुम्भो समुख्यया सुरसेनया स्वाहा ॐ तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटा क्रुद्धा हन्तुं देवी पुपायय स्वाहा ॐ आजगाम महावीर्यः शुम्भोऽपि स्मवनेर्वृतः निहन्तुं चण्डिकाङ्गोपात् कृत्वा युद्धन्तु मातृभिः स्वाहा ॐ ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोऽग्निमेहयोरपरिषतो स्वाहा ॐ चिच्छेदास्तां शरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडनामास चाङ्गेषु शस्त्रोभिरुसरेश्वरो स्वाहा ॐ निशुम्भो निशितं खड्गं चर्मदासाजसप्रभम् अताडिधर्मोद्रसिंहं देव्या वाहनमुत्तमं स्वाहा ॐ ताडिदेवाहने देवीक्षरपेणासमुत्तमम् निशुम्भस्यासि जच्छेदतर्मजाप्त्यष्टचन्द्रकं स्वाहा ॐ छिन्ने धर्मणि खड्गे च चक्तिनिक्षेपसोऽसवः तामप्यस्यद्विधा चक्रे चक्रेणाभिमुखा गताम् ॐ कोपात्मातो निशुम्भोऽशूलं चक्राहदानवः आजातं मुष्टिपातेन देवी तच्चाप्यचोर्मदस्वाहा ॐ आदित्यादृतां सोऽभिक्षेपचण्डिकां प्रति साभिदेवयात्रशूलेन परिणामस्मत्त्वमागता स्वाहा ॐ ततः परशुहस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोभिर्पातगतभूतले स्वाहा ॐ तस्मिन्वदते भोमो निशुम्भे भीमविक्रमे भ्रातर्यतीव सङ्क्रुद्धः प्रजयो हन्तुमम्बिकां स्वाहा ॐ सरथस्तस्तथात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टापुरतुलैर्व्याप्याशे बभौ न भत्वाहा ॐ तमाजान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं जापथनुधश्चकारातीव तस्सहं स्वाहा ॐ पूर्णयामास गुरोणजघण्टास्मनेन च समस्तदैत्यसैन्यानां तेजोपदविधायिनः स्वाहा ॐ तदसिंहो महानादेश्चायते प्रणामदैः पूर्णयामास गणङ्गान्तथैव दिशोदश स्वाहा ॐ तदकाली समुत्पद्यगणं क्ष्मामताडजत् कराभ्यां तन्निधानेन प्राक्स्मनास्ते विरोहिता स्वाहा ॐ अट्टाट्टः सरसमशिवदूती चकारः तेष्शक्तेर्सहस्रेषु शुम्भकोपं परञ्जयो स्वाहा ॐ दुरात्मं स्तिष्ठतिष्ठे दिव्यादहाराम्बिकाजदा तदादयेत्यभिहितं देवीराकाशसंस्थिते स्वाहा ॐ शुम्भेनागत्य ज्वालातिभीषणा आजान्तीवह्निकूटाभासानि रस्ता महोल्कजा स्वाहा ॐ सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्मरो भोरोचितमानवनीपथे स्वाहा ॐ शुम्भमुक्ताञ्छनान् देवी शुम्भस्तत्प्रहिताञ्छनान् चिच्छेदस्वशरेरुग्रेशतशोथसहस्रश स्वाहा ॐ तपस्सा चण्डिका क्रुद्धा शूलेन भुजगानदम् सतताभिरतो भूमो मूर्च्छतो नृपातः स्वाहा ॐ ततो न शुम्भः सम्प्राप्त चेतनामात्मकार्मुकः आदघानशरीरदेवीं कालीं शरणं तथा स्वाहा ॐ पुरस्य कृत्वा बाहो नामीतं धरुजेश्वरः चक्रायुतेन विदितश्चादयामास चण्डिकां स्वाहा ॐ ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदचानि चक्राणि स्वशरैः साजकांश्च तान् स्वाहा तदानुशुम्भा वेगेन गदा मादाय चण्डिकाम् अभ्यधावत वयहन्तं दैत्यसेना समावृत स्वाहा ॐ तस्यापतत एवाशु गदां चच्छेद चण्डिका खड्गेण शतधारेण सचशूलं समाददे स्वाहा ॐ शूलहस्तं समाजान्तं निशुम्भमरार्दरम् हृदिर्याधशूलेन वेदादित्येन चण्डिका स्वाहा ॐ भिन्नस्य तस्य शूलेन हृदयान् निःसृतोपरः महाबलो महावीर्यस्तिष्ठेत पुरुषोपदान् स्वाहा ॐ तस्य निष्क्रामतो देवी प्रहस्य स्मनवत्तदः शिरश्चिच्छेद खड्गेण तदोसा भवदद्भुति स्वाहा ॐ तदसिंहश्च खादोऽग्रं दंष्ट्राक्षन्न शिरोधरान् असुरांस्तां स्थिता काणी शिवदूती तथा परान् स्वाहा ॐ कौमारी शक्तिर्भृतिनाट्ये जन्ये सर्वमहासुराः ब्रह्माणि मन्त्रभूते यतो येनान्ये निराकृताः स्वाहा ॐ माहेश्वरी त्रशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघटनकेचूर्णीकृता भुवि स्वाहा ॐ खण्डं खण्डं चक्रेण वैष्णवजातानवाः कृताः वज्रेण चेन्द्रिय हस्ताग्रोपेण तथा परे स्वाहा ॐ केचित् विनेशरसुराः केचिन्नष्टा महाहवाद भक्षिता च परे काली शिवदूती मृगाधिपैः
ॐ स्वाहा ॐ नमो देव्ये महादेव्ये शिवाये सततं नमः नमः प्रकृत्यै भद्रायै निजताः प्रणतास्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सर्वमङ्गलविग्रहायै भगवत्यै वाग्भवबीजाधिष्ठात्रे श्रीमहाकाली देव्यै नागवल्लीधनध्वजयुतां कुङ्कुमाक्षतपुष्पैरभ्यर्चितां सघृतां कूष्माण्ड इक्षुखण्डसहितां इमां महाहुतिं समर्पयामि नमः स्वाहा ॐ जयन्ते मङ्गलकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवाधात्री स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवते एकचत्वारिंशन्मन्त्रात्मिका नवमाध्याय देवता अविनाभावपुरुषप्रकृतिशिवार्धनारी वेशी भक्तजनचिरकाङ्क्षितपुरुषार्थप्रदानचिन्तामणे सदाशिववामार्थशक्तिभागे वागार्थप्रपञ्चातीतपरशिवभागधेजे चिद्विलास श्री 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 शिवार्धनारीश्वरी देवी श्री सप्तशती चण्डिका प्रीयताम् जय दुर्गे शिवदुर्गे हर दुर्गे ध्यानम् उत्तप्तहेमुरुजिराम् रविचन्द्रवह्निनेत्राम् धनुश्शरयुताम् कुशपाशशूलम् रम्यैर्भुजैश्चलततीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदयामि धृतेन्दुलेखाम् ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच स्वाहा ॐ निशुम्भन्यतं दृष्ट्वा परातरं प्राणसंवितं हन्यमानं बलं चेव सम्भक्रुद्धो प्रवीर्तत स्वाहा ॐ बलाबले पाद्दुष्टे त्वं मातृके गर्वमावह अन्यासां बलमाश्रित्य युद्धसे जातिमानिनी स्वाहा ॐ देव्युवाच स्वाहा ॐ देवैवाहं जगत्यत्र त्वदीया काममापरा पश्येता दुष्टमय्ये भूषन्त्यो मध्यभूतय स्वाहा ॐ ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो जग्मुरे देवासीत् तदाम्बिका स्वाहा ॐ देव्युवाच स्वाहा ॐ अहं विभूत्या बहुधर्यरूपेर्यदा स्थिता तत्संहृतं मजेके प्रतिष्ठां राजो स्थिरो भव स्वाहा ॐ ऋषिरुवाच स्वाहा ॐ तत्प्रवृते यद्धन् देव्या शुम्भस्य दोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं स्वाहा ॐ शरवर्षैश्चितैस्तथास्त्वैर्देवदारुणैः तयोर्युद्धमभवद्भूय सर्वलोकभयङ्करं स्वाहा ॐ दिव्यान्यस्त्राणि सशोभमुजे जान्यथाम्बिका भवन्यतानि दैत्येन्द्रसत्प्रतिघातकर्तृभिः स्वाहा ॐ मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरि भुवञ्जलीलदेवो ग्रहुङ्कारोच्चारणादिभिः स्वाहा ॐ ततः शरशरीर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनश्चिच्छेदतेषुभिः स्वाहा ॐ छन्नेन्द्रदेत्येन्द्रस्तथा शक्तिपथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थितां स्वाहा ॐ ततः खड्गमपादाय श्रुतेन्द्रं च भानुमद अभ्रावरदां देवीं दैत्यानामधिपेश्वर स्वाहा ॐ तस्यापतदेवाश खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चतैर्माणैश्चर्मचार्ककरामलं स्वाहा ॐ हताश्वस्रदादेत्यश्चण्डधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिकानधनोत्यत स्वाहा ॐ चिच्छेदापतमस्तमुद्गरं निषदैश्वरीः वृथाभिसाभ्यदावत्तां मुष्टिमत्यं व्यवेगवान् स्वाहा ॐ समुष्टिं पादगामासहृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनो रस्यदाडयत् स्वाहा ॐ तरप्रहाराभिरथोरिपपातमहीतले सहीर्चराजः सहसा पुनरेव ततोत्थितः स्वाहा ॐ उत्पत्त्यज प्रकृत्योच्चैर्देवीं गगनमात्थितः तत्रापि सा राधारायुधे तेन चण्डिका स्वाहा ॐ नियध्वङ्घे ददादेत्यश्चण्डिका च परस्परं चक्रतः प्रथमं सिद्धमनिस्मयकारकं स्वाहा ॐ ततो नियुद्धं सुजलं कृत्वा तेनाम्बिका सह उत्पाद्यभामयामास विक्षेपधरणीतले स्वाहा ॐ सक्षिप्तो धरणीं प्राप्य मुष्टिमत्यं जनेगितः अभ्यधावति दृष्टात्मा चण्डिकानिधनेच्छया स्वाहा ॐ तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पादयामास भित्ताशूलेन वक्षसि स्वाहा ॐ सगदा सुप्रभातोऽर्यां देवी शूलाग्रविक्षतः
चालयन् सकलां पृथ्वीं साभ्युद्वीपां समर्पतां स्वाहा ॐ ततः प्रसन्नमभयं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमदीपामनिर्मलं च भवन् नमः स्वाहा ॐ उत्पातरेखाः सोल्काले प्राणसमस्ते शमययोः सरितो मार्गवाहिन्यस्तथा संस्तत्र पादते स्वाहा ॐ ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्णहते तस्मिन् गन्धर्वारणितं जगः स्वाहा ॐ अवादयंस्तथैवान्ये नृदस्याप्सरोगणाः बभुपुण्यास्तथा वाता सुप्रभो भूद्दिवाकर स्वाहा ॐ रज्ज्वलश्चाग्नयः शान्ताः शान्तादिग्जनितस्वनाः ॐ स्वाहा महादेव्ये शिवाजे सततं नमः नमः प्रकृत्ये भद्राये निजताः प्रणतास्मतां साङ्गाये सपरिवाराये सवाहनाये सायुधाये सशक्तिकाये सर्वमङ्गलविग्रहाये भगवत्ये सिंहवाहनाये त्रिशूलपाशधारिण्ये श्रीकौशिकी देव्ये नागवल्लीर्णध्वजयुतां कुङ्कुमाक्षतपुष्पैरभ्यर्चितां सभृतां मादीफलसहितां इमां महाहुतिं समर्पयामि नमः स्वाहा ॐ तदन्ते मङ्गलकाले भद्रकाले कपालिने दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती द्वात्रिंशन्मन्त्रात्मिका दशमाख्याय देवता पादावनतभक्तजनाभीष्ट सर्वसम्पत्करी मन्दस्मितद्विगुणीकृतरक्तां शुकुम्बाधरे विमलाजत विमलरमणीय करुणाकटाक्षलहरी श्रीशिवानन्दकरी मंजुल सौंदर्य केडीपुरी सौभाग्य सौलभ्य सौमुख्य सौंदर्य रत्नाकरी श्री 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 कामेश्वरी देवी श्री सप्तशती चंडिका प्रीजतां जगदुर्गे शिवदुर्गे हरदुर्गे ध्यानं बालविद्युतबिन्दुकिरीटां दुङ्गकुचां नगत्रजदुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीम् ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच स्वाहा ॐ देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं तुष्टवरिष्ठलाभाद्विकाशिवक्त्राब्जविकाशिताशा स्वाहा ॐ देवी प्रपन्नार्थहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वन्तमेश्वरी देवि धराचरस्य स्वाहा ॐ आधारभूतादिकलस्त्वमे कामही स्वरूपेण जगत्स्थितासि अपां स्वरूपस्थितयात्मये तदाप्यायते कृष्णवलङ्घवीर्ये स्वाहा ॐ त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुविमुक्तिहेतु स्वाहा ॐ विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु वैकया पूरितमं भजे तत्काले स्तुतिस्तव्य परापरो स्वाहा ॐ सर्वभूतायुधा देवी भवति मुक्तिप्रदायिनी त्वं स्तुतास्तुतये कामा भवन्त परमोक्तयः स्वाहा ॐ सर्वस्य बद्धरूपेण नस्य हृदयं स्थिरे स्वर्गापवर्गदे देवि नारायण नमोऽस्तुते स्वाहा ॐ कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्य परतो शक्ते नारायण नमोऽस्तुते स्वाहा ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायण नमोऽस्तुते स्वाहा ॐ सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायण नमोऽस्तुते स्वाहा ॐ शरणागतिदीनात्मपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायण नमोऽस्तुते स्वाहा उत्तमानस्थे ब्रह्माणि रूपधारिणि कोशाम्भक्षरिके देवि नारायण नमोऽस्तुते स्वाहा ॐ त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायण नमोऽस्तुते स्वाहा ॐ मयूरकुलवृते महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायण नमोऽस्तुते स्वाहा ॐ शङ्खचक्रदाशार्ङ्गगृहीतभरणायुधे प्रसीद वैष्णवी रूपे नारायण नमोऽस्तुते स्वाहा ॐ गृहीतोग्रहाचक्रदंष्ट्रोद्धरसंहरे वराहरूपिणि शिवे नारायण नमोऽस्तुते स्वाहा ॐ नृसिंहरूपेण अग्रणहन्तं दैत्यान् कृतोद्यमे
त्रैलोक्यत्राणसहिते नारायण नमोऽस्तुते स्वाहा ॐ किरीटमहावज्रे सहस्रदेवाज्वले वृत्रप्राणहरे चेन्द्रनारायण नमोऽस्तुते स्वाहा ॐ शिवदूते स्वरूपेण हतदेत्य महाबले घोररूपे महारामे नारायण नमोऽस्तुते स्वाहा ॐ दंष्ट्राकराळमदिने शिरोमाला विभूषणे चामुण्डे मुण्डमदने नारायण नमोऽस्तुते स्वाहा ॐ लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्मृते ध्रुवे महारात्रि महाराजे नारायण नमोऽस्तुते स्वाहा ॐ मेधे सरस्वतिवरे भूतिमा भविदामसि वेदे त्वं प्रसीदेशे नारायण नमोऽस्तुते स्वाहा ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते स्वाहा ॐ एतत्ते वदनं सौम्यल्लोचनत्रयभूषितं पादुनः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते स्वाहा ॐ ज्वलयाकरालमत्युग्रमशेषा सरसूदनं त्रिशूलं पादुनो भीतेर्भद्रकालि नमोऽस्तुते स्वाहा ॐ हिनस्तुतेत्यनेजांसि स्वरेणा पूर्यया जगत् सा खण्डा पादुनो देवि पापेभ्यो नस्तुतानि स्वाहा ॐ असुरासर्पशापङ्कचर्चितस्य करोज्ज्वलः शुभाजखड्गो भौतिदण्डिके त्वां नतावयं स्वाहा ॐ रोगानशेषानमहंसि दुष्टारुष्टानुकामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणान् त्वामाश्रिताह्याश्रितां प्रयान्ति स्वाहा ॐ एतत्कृतं त्वयात्यधर्मद्विषां देवि महासुराणां रूपेणेकैर्बहुधात्ममूर्तिं कृत्वान्तिके तत्परलोकिकान्या स्वाहा विद्याशास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु जगात्मदन्या मम प्रकृतेति महान्धकारे विभ्रामयत्येतदेव विश्वं स्वाहा ॐ रक्षांसि यत्राग्रविशाश्च नागा यत्रारयोदस्य बलानि यत्र दावानलो यत्र ददाभ्यमध्ये तत्र स्थितात्मं परिभास विश्वं स्वाहा ॐ विश्वेश्वरित्वं परिभास विश्वं विश्वात्मिकाधारकसीति विश्वं विश्वे समञ्जा भवति भवन्ति विश्वाश्रयाजयत्प्रयभक्तिनम्रा स्वाहा ॐ देवी प्रसीद परिपालजनोरिभीतेर्नित्यं यथा सर्वथा धनमेव सद्यः पापानि सर्वजगतां प्रसमन्वजासोत्पादपादजलितांश्च महोपसर्गान् स्वाहा ॐ प्रणदानां प्रसीदत्वं देवी विश्वार्तिहारिणि त्रैलोक्यमासनाभीड्ये लोकानां वरदा भव स्वाहा ॐ देव्यवाच स्वाहा ॐ वरदाहं सुरगणावरय्यन् मनसेच्छथा तन्द्रणर्थं प्रयच्छामि जगदामपकारकं स्वाहा ॐ देवाऊच स्वाहा ॐ सर्वाबाधा प्रसरन् त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्देरि विनाशनं स्वाहा ॐ देव्यवाच स्वाहा ॐ दैवस्पदेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भानिशुम्भस्यैवान्यामुत्पत्स्यते महाधरो स्वाहा ॐ नन्दगोपरहे जाता यशोदा गर्भसम्भव तस्थो नाशयिष्यामि विन्ध्याचलनिवासिनी स्वाहा ॐ पुनरप्यतिरोद्रेण रूपेण पृथिवीतले अवतीर्य हरिष्यामि विप्रदीप्तां स्तुतानवान् स्वाहा ॐ भक्षयन्त्याश्च दानवग्रान् वैप्रदीप्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिनी कुसुमोपमा स्वाहा ॐ ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां स्वाहा ॐ भूतस्य भूलाशिक्ष्यामनावृष्ट्यामनम्भसि मनुभिः संस्तुता भूमो सम्भविष्यां यजोनिधा स्वाहा ॐ ततश्चतेन नेत्राणान् निरीक्षिष्यामि जन्मुनीन् कीर्तयिष्यन्ति मरुदाश्चदाक्षीमिति मां ततः स्वाहा ॐ ततोऽखिलोकमात्मदेह समुद्भवैः भरिष्यामि सदा शाखैरावृष्टे प्राणधारकै स्वाहा ॐ शाकम्भरेति विख्यातं तदादास्यां यहं भुवि तत्रैव जपतिष्यामि दुर्गमाख्यं महासुरं स्वाहा ॐ दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं जलाभीमं रूपं गत्वा हिमाचले स्वाहा ॐ रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां वर्यः सर्वे स्तोष्यन्त्यानम्रमूर्तय स्वाहा ॐ भीमादेवी विख्यातं तन्मे नाम भविष्यति उदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति स्वाहा ॐ तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ये षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं स्वाहा ॐ भ्रामरीतमाल्लोकास्तदास्तोष्यन्तु सर्वतः युद्धं यदा यदा बाधा दानवोत्था भविष्यति स्वाहा ॐ तदा तदा
करिष्याम्यदि संक्षयम् ॐ स्वाहा ॐ नमो देव्ये महादेव्ये शिवाये सततं नमः नमः प्रकृत्यै भद्रायै निदताः प्रणतास्पदाम् साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै सर्वमङ्गलविग्रहायै सर्वनारायणी देव्यै नागवल्ली तदध्वजयुताम् कुङ्कुमाक्षतपुष्पैरभ्यर्चिताम् सभृताम् दाडिमीफलसहिताम् इमां महाहुतिं समर्पयामि नमः स्वाहा जयन्ते मङ्गलकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती पञ्चपञ्चाशन्मन्त्रात्मिका एकादशाध्याय देवता समकालोदितशतकोटिसौधामिनी आकाशशरदिन्दुबिम्बा प्रविमल पद्मानना विकासकुन्दतन्तूवडी शोभितमतिरामदकलमन्दहासे शरणार्तिजन हृदय नित्य निवासे वरदा भज पाशाङ्कुशहस्ते अविवाक्पत परशिव वामाङ्कनिलये प्रणतजन परिपूरित सकल सम्पदे श्री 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 भुवनेश्वरी देवी श्री सप्तशती चण्डिका प्रीयताम् जय दुर्गे शिव दुर्गे हर दुर्गे ध्यानम् विद्युद्दाम समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदाशिखेटविशिखांश्चापं गुणन्तर्जनीं बिभ्राणमनिलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे ॐ नमश्चण्डिकायै ॐ देव्युवाच स्वाहा ॐ एभिस्तवैश्च मान्नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयं स्वाहा ॐ मधुकैर्मनाशनं च मिथिला सर्वघातनं कीर्तयिष्यन्ति तद्भद्भदं शम्भनि शम्भयो स्वाहा ॐ अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति देवदेव भक्त्या मम माहात्म्यमुत्तमं स्वाहा ॐ न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानजापदः भविष्यतिरदायद्धिरं विदेवेष्टविदोदनं स्वाहा ॐ शत्रुतो न भयन्दस्य दस्युतो वानरागतः न शस्त्राणलतो लोकात् कदाचित् सम्भविष्यति स्वाहा तस्मात् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यजनं हि तत्स्वाहा ॐ उपसर्गान्वेषां स्तु महामारी समुत्थमान् तथा त्रिविधमुत्पादं माहात्म्यं शपयेन्मम स्वाहा ॐ यत्र तत्पठने सम्यक् नित्यमाददने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं स्वाहा ॐ बलिप्रदाने पूजाय भक्तिकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च स्वाहा ॐ जानता वा बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या बन्धिहोमं तथा कृतं स्वाहा ॐ शरत्काले महापूजा कृते च वार्षिके तस्यां ममेतन्माहात्म्यं शर्ताभक्तसमन्वित स्वाहा ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यामत्प्रसादेन भविष्यदरसंशय स्वाहा ॐ शर्ताममेतन्माहात्म्यं तथा योत्पत्तजः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् स्वाहा ॐ नृपवः संख्यकल्यान्ति कल्याणं चोपपद्यते नन्दतेजकुलं पुंसां माहात्म्यं मम शृण्वतां स्वाहा ॐ शान्तिकर्मणि सर्वत्र ददातु स्वप्रदर्शने ग्रहपीडासु जोग्रासु माहात्म्यं शृणुयान्मम स्वाहा ॐ उपसर्गाश्च मय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नृभिर्दुष्टं सुस्वप्नमुपजायते स्वाहा ॐ बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे षडुणां मैत्रीकरणमुत्तमं स्वाहा ॐ दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं स्वाहा ॐ सर्वं ममेतन्माहात्म्यं मम सन्निधिकारकं फलपुष्पार्थधूपैश्च गन्धदीपैस्तथोत्तमैः स्वाहा ॐ विप्राणां भोजनैर्होमैः प्रोक्षणीभिर्हर्निशम् अन्यैः सर्वधैर्भोगैः प्रदानैर्वत्सरेण या स्वाहा ॐ प्रीतिर्मे क्रियते सास्मिन् सकर्षगुरुवे श्रुते श्रुतं हर्य पापानि तथारोग्यं प्रयच्छति स्वाहा
ఓం రక్షాం కరోతు భూతేభ్యో జన్మనాం కీర్తనం మమ యుద్ధ్యాశూరదం యన్మే తుష్టదీత్యతిబర్హణం స్వాహా ఓం తస్మిన్ శ్రుతేన కృతం భయం పుంసాం దదాయతే పుష్పాభస్తదోజాశ్రాశ్చ బ్రహ్మర్షవికృతా స్వాహా ఓం బ్రహ్మణాచకృతాస్తాస్తు ప్రయచ్చంతి శుభాం వదిం అరణ్యే ప్రాంతరే వా విదావాగ్నిపరిపాలిత స్వాహా ఓం తస్య ధర్మావృతశూన్యే గృహీతో వాపి శత్రుభిః సింహవ్యాఘ్రానుజాతో వా వనే వా వనహత్తిభిస్వాహ ఓం రాజ్ఞా కృతేన రాజ్ఞప్నోబద్ధాబంధగతోపి వా ఆభూర్ణితో వా మాతేన స్థితప్నోతే మహార్ణవే స్వాహా ఓం పవత్సజాపి శస్త్రేషు సంగ్రామే భృషదారుణి సర్వా బాధాసు ఘోరాసు వేదనాత్యర్థితోపి వా స్వాహా ఓం స్మరణవేద చరితం రామచ్చేత సంకటాత్ అప్రభావాత్ సింహాత్యాదస్య వో వైరిణస్తథా స్వాహా ఓం దూరాదేవ పరాజంతే స్మరితః చరితం మమ స్వాహా ఓం ऋषरवात स्वाहा ओम वित्युक्त्वा सा भगवती चण्डिका चण्डविग्रहा स्वाहा ओम पश्यतामेव देवानां तत्रैवान्तरिधीयता तेऽपि देवानि रातङ्का स्वाधिकाराञ्जथा पुरा स्वाहा ओम यज्ञभागवतः सर्वे चक्रुर्विनिहतारजः दैत्याश्च देव्यानिहते शुम्भे देवरिपूजति स्वाहा ओम जगद्विध्वंसके तस्मिन् महाग्रे तुलविक्रमे विशुम्भे च महावीर्ये शेषाः पातालराजज स्वाहा ओम एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भोज कुरुते भूतजगतः परिपालनं स्वाहा ओम तजेतन्मोक्ष्यते विश्वं सेव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टारिद्धं प्रयच्छति स्वाहा ओम यातन्त्रे सकलं ब्रह्माण्डं मरुजेश्वरा महाकाल्या महाकाले महामारी स्वरूपया स्वाहा सेवकाले महामारी सेव सृष्टिर्भवत्यजा स्त्रीङ्करोतु भूतानां सेवकाले सनातने स्वाहा ओम भवकाले नृणां सेवलक्ष्मीर्वृद्धिप्रदागृहे सेवाभावे तथा लक्ष्मीर्विनाशालोपजायते स्वाहा ओम स्तुता सम्पूजिता पुष्पैः धूपगन्धादिभिः तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम् ओम स्वाहा ओम नमो देव जय महादेव जय शिवा जय सततं नमः नमः प्रकृत्ये भद्राजय निजता प्रणदास्मतां सांगाजय सपरिवाराजय समाहनाजय साजुधाजय सशक्तिकाजय सर्वमङ्गलविग्रहाजय भगवत्यै बालात्रिजक्षरे मन्त्राधिष्ठात्रिजय श्रीबाला त्रिपुरसुन्दरी देव्यै नागपल्ले तलध्वजलतां कुङ्कुमाक्षतपुष्पैर्भर्चितां सघृतां बिल्वफलसहितां इमां महाहुतिं समर्पयामि नमः स्वाहा मंगलाकाले भद्रकाले कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते अनेन दिव्यमङ्गलहोमेन सन्तुष्टा भगवती एकचत्वारिंशन्मन्त्रात्मिका निशितखरतरुपरनिखरनिमितलितरिपुकुलनिकरे वीरसिंहबाहे श्मशानवासरते त्रिपुरहर रुद्रपरोहरे कृष्णभूषधुर्मुण्डकपालमालाकरी मेघनीलगरुच्छाया भीषणे निजभक्तशोकनाशकनिपुणे प्रेमानुरक्तकटाक्षवीक्षणे क्रूरासुररुधिरपानलालसे कालानलभासे ज्वालावली दीर्घजिह्वानने श्री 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 शूलिनी देवी श्री सप्तशती चंडिका प्रीयतां जय दुर्गे शिवदुर्गे हरदुर्गे ध्यानम् बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशपराभीतिर्धारयन्तीं शिवां भजे ओम नमश्चण्डिकायै ओम ऋषिर्वाच स्वाहा ओम एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावासा देवी जगेदं धार्यते जगत्स्वाहा ओम विज्ञातुदेव कृजते भगवद्विष्णुमायया तजात्ममेशमेष्यश्च तदेवान्ये विवेकिनः स्वाहा ओम मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति जापरे तामुपैहि महाराज शरणं परमेश्वरीं स्वाहा ओम आराधिता से मनुनां भोगस्वर्गपवर्गदा स्वाहा ओम मार्कण्डेय उवाच स्वाहा ओम विदुतस्य सुरभः शरणाधिपः स्वाहा ओम प्रणिपत्य महाभागं तमृषं शंसितप्रदं निर्मिन्नोदिमवत्वेन राज्यापहरणेन च स्वाहा
ఓం తపసేశతమేశ్యో మహామునే సందర్శనార్థం బాణానదీ పూర్ణ సంస్థిత స్వాహా ఓం సర్వైష్యస్తపస్తే దేవీ సూక్తం పరం జపన్న తోస్మిన్ పురుణే దేవ్యా కృత్వా మూర్తిం మహీమహీం స్వాహా ఓం అర్హణాంతకృతస్తస్య పుష్పధూపాగ్నిదర్పణైః నిరాహారో యథాహారో తన్మనస్కౌ సమాహితో స్వాహా ఓం తదస్తో నిజరాత్రా సగక్షితం ఏవం సమారాధజతస్త్రిభిర్వర్షైర్జతాత్మనో స్వాహా ఓం పరిదుష్టా జగత్ధాత్రే ప్రత్యక్షం బ్రాహచండికా స్వాహా ఓం యత్ప్రార్థనేత్మజా భూభక్తజాత కరుణందన మత్తస్తత్ప్రాప్యతాం సర్వం పరిదుష్టా దదామి తత్స్వాహా ఓం మార్కణేయ ఉవాచ స్వాహా ఓం తదో భవ్రేణురాజ్యమభిభ్రంశ్యం జగన్మని అత్రేపతిరిదం రాజ్యం హతశత్రుబలం బలాత్ స్వాహా ఓం సోపవేశ్యస్తదో జ్ఞానం భవ్రేణుర్మిన్నమానసః మమేత్యహమయప్రాజ్ఞ సంగవిచ్యుతికారకం ఓం దేవ్యవాచ స్వాహా ఓం స్వల్పేరహో భండపతే స్వం రాజ్యం ప్రాప్స్యతే భవాన్ స్వాహా ఓం హత్తారిపోనిస్ఖలితం తవ తత్ర భవిష్యతి స్వాహా ఓం వైష్ణభోజ సంప్రాప్య జన్మదేవాద్వివస్వత స్వాహా ఓం సావర్ణికో నామ మనుర్భవాన్ భవిష్యతి స్వాహా ఓం వైశ్యవర్యత్వజాజశ్చ వరోస్మత్వోభివాంఛిత స్వాహా తం ప్రయచ్ఛామి సంసిద్ధేతమజ్ఞానం భవిష్యతి స్వాహా ఓం మార్కండేయ ఉవాచ స్వాహా ఓం ఇది దత్తాదోర్దేవీ యథాభిలషితం పరం స్వాహా ఓం బహూగాంతర్హితా సత్యో భక్త్యాదాభ్యామభిష్టుతా ఏవం దేవ్యా పరల్లబ్ధ్వా పురతః క్షత్రియర్షభ స్వాహా ఓం సౌర్యాజన్మ సమాసాద్య సావర్ణిర్భవితామన స్వాహా ఓం ఏవం దేవ్యా పరల్లబ్ధ్వా సురతః క్షత్రియర్షభః సూర్యాజన్మ సమాసాద్య సావర్ణిర్భవితామనుః క్లీం ఓం స్వాహా ఓం నమో దేవ్యై మహాదేవ్యై శివాజై సతతం నమః నమః ప్రకృత్యై భద్రాజై నియతా ప్రణదాస్మతాం సాంగాజై సపరివారాజై సవాహనాజై సాయుధాజై సశక్తగాజై సర్వమంగళ విగ్రహాజై మహాషోడశీ మంత్రాధిష్టాత్రిజై అనంతకోటి శక్తి సహితాజై శ్రీ విద్యాజై శ్రీ మహాత్రిపుర సుందరీ దేవ్యై నాగవల్లీ దళద్వయయుతాం కుంకుమాక్షత పుష్పైరభ్యర్చితాం సహృదాం కదలీఫల సహితాం ఇమాం మహాహుతిం సమర్పయామి నమః జయంతి మంగళకాలే భద్రకాలే కపాలినే దుర్గా క్షమాయువాధాత్రే స్వాహా వధానమోస్తుతే అనేన దివ్యమంగళ హోమేన సంతుష్టా భగవతి ఏకోనత్రింశన్మంత్రాత్మికా త్రయోదశాధ్యాయ దేవత శిష్టజనావనావతారే శుభురంధి దృష్టమహిష శుంభ నిశుంభాజియానవకులహంత్రీ రమణీయ వాణీస్తవ గానామవాద కృణతు కరణుత వీణాతంత్రీ నటజన రోమ శోక పూజిత బాధా నిహంత్రీ పాద ప్రణత దీనార్థజనే దయామానహంత్రీ శ్రీ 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 విద్యాదేవి శ్రీ సప్తశతి చండికా ప్రీయతాం జయ దుర్గే శివ దుర్గే హర దుర్గే నమః పార్వతీ పతయే హర హర మహాదేవ హర జగదంబ విశ్వపాలిని మాతా కీ జై. అమ్మవారి హోమం ఇప్పుడే పూర్తయింది. ఇప్పుడు లలితా సహస్రనామ పారాయణం బ్రాహ్మణులందరూ సంధ్యావందనం చేసుకొని వచ్చిన తర్వాత
7 గంటలకి కరెక్ట్గా పూర్ణావతి, ఒక 20 నిమిషాల తర్వాత పూర్ణావతి, సువాసిని పూజ, కన్నికా పూజ, ఆ తర్వాత వచ్చేసి మహాపూర్ణావతి 7 o'clock. లలితా సహస్రనామం అందరూ కలిసి చదవండి. అమ్మవారిని మనం మంత్రరూపంగా మనం పిలుద్దాం, ఆరాధిద్దాం.